ఓం శ్రీ మహాగణాధిపతయే నమః. శ్రీ మహాసరస్వత్యే నమః. శ్రీ గురుభ్యో నమః. హరి ఓం. గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆన శృణ్వన్నోతిభిः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजनीवती दीनामवित्र्यवतु गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः. श्रीगुरुभ्यो नमः. हरिः ओम्. नूरीरिषोमापराधाः येन सपत्नापदे भवन्त्विन्द्राग्निभ्यामो बाधामहे तान् वसवो रुद्रादित्यानुपरिस्पृशं मोग्रं चेत्तारमिति राजवक्रन् अर्वाञ्चमिन्द्रममुतो हवामहे योगो जिद्धनयति स्वजित्यः इमन्नो यज्ञं विहवेधिरस्वास्य कुर्मो हरिवो मेति दन्त्वा देवीं वाचमतिनें तदेवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेशमूर्जन्धुहानाधेनुर्वागस्मानपुदुष्टुतैतु अयं मुहूर्तः सुमुहूर्तो अस्तु. एतत् सुमुहूर्तकाले सूर्याधीनानवानां ग्रहाणाम् अत्यंत आनुकूल्यता फलसिद्धिरस्तु. शुभमस्तु. श्री महागणाधिपतये नमः. श्री महासरस्वत्यै नमः. श्री गुरुभ्यो नमः. हरिः ओम्. उद्दीप्य स्वजातवेदोपघ्नन्निरुतिं मम वसुर्गुश्च मह्यमावह जीवनं च दिशो दश आध्रं ज्वलति ज्योतिरहमस्मि ज्योतिर्ज्वलति ब्रह्महमस्मि यो अहमस्मि ब्रह्म अहमस्मि अहमस्मि ब्रह्म अहमस्मि अहमेवाहं मां जुहोमि स्वाहा. लक्ष्मीनारायण स्वरूपदेवदेवताभ्यो नमो नमः. प्रार्थनापूर्वक नमस्काराणि समर्पयामि. ओम यस्यवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलं. शुक्लां वरदं विष्णुं सवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तयेत्. तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपतेतेऽङ्घ्रियुगं स्मरामि. यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयोर्भूतिध्रुवा नीतिर्मतिर्मम. स्मृते सकलकल्याणभाजनमुत्र जायते पुरुषस्तमृजं नित्यं प्रजामि शरणं हरिं. सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं. येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः. लाभस्तेषां जयस्तेषां कृतस्तेषां पराभवः. येषामिन्द्रीवरस्यामो हृदयस्थो जनार्दनः. आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्. सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते. श्रीलक्ष्मीनारायणाभ्यां नमः. उमामहेश्वराभ्यां नमः. वाणीहिरण्यगर्भाभ्यां नमः. शचीपुरन्दराभ्यां नमः. अरुन्धते वसिष्ठाभ्यां नमः. श्रीसीतारामाभ्यां नमः. ओं सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमः. मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव. इष्टदेवताभ्यो नमो नमः. कुलदेवताभ्यो नमो नमः. ग्रामदेवताभ्यो नमो नमः. सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमो नमः. ओं शुभमस्तु. आचम्या. ओं केशवाय स्वाहा. ओं नारायणाय स्वाहा. ओं माधवाय स्वाहा. गोविंदाय नमः. विष्णवे नमः. मधुसूदनाय नमः. त्रिविक्रमाय नमः. वामनाय नमः. श्रीधराय नमः. श्रीशाय नमः. पद्मनाभाय नमः. दामोदराय नमः. संकर्षणाय नमः. वासुदेवाय नमः. प्रद्युम्नाय नमः. निरुद्धाय नमः. पुरुषोत्तमाय नमः. दोक्षाय नमः. नारसिंहाय नमः. अच्युताय नमः. जनार्दनाय नमः. उपेन्द्राय नमः. हरे नमः. श्रीकृष्णाय नमः. श्रीकृष्णपरब्रह्मणे नमो नमः. उत्तिष्ठन्तु भूतपिशाचा एते भूमिभारकाः एतेषामरोधेन ब्रह्मकर्मसमारभेः. ममापो ज्योतिर्सोमृतं ब्रह्मभूर्भुवः सुवरों मम यजमानस्य उपात्तसमस्तदक्षेद्वारा श्रीपरमेश्वर उद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं शुभाभ्यां शुभे शोभनमुहूर्ते श्रीमहाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे
जिम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुव्यप्रदेशे कृष्णागोदावर्योर्मध्यदेशे यजमानस्य आश्रितविप्रगृहे लक्ष्मीनिवासगृहे समस्तदेवता ब्राह्मण हरिहर गुरुचरणसन्निधौ अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन क्रोधिनाम संवत्सरे उत्तरायणे वसंत ऋतौ चैत्रमासे कृष्णपक्षे अद्य चतुर्थ्योपरि पंचम्यां शुभवासरे शुभवासरे भानुवासरे शुभयोगे शुभनक्षत्रे शुभकर्णे एवं गुणविशेषविशिष्टायां शुभदितौ श्रीमान् श्रीमतः गोत्रः नामधेयः आत्रेयस गोत्रः गणेश शर्मा नामधेयः धर्मपत्नी समेतस्य श्रीमान् श्रीमतः गोत्रोद्भवस्य आत्रेयस गोत्रोद्भवस्य गणेश शर्मा नामधेयस्य धर्मपत्न्याः भानुकोटेश्वरी नामधेवत्याः यजमानस्य ज्येष्ठकुमार्याः श्रीदेवी नामधेवत्याः कनिष्ठकुमार्याः सर्वाणी नामधेवत्याः यजमानस्य समातृकस्य आत्रेयस गोत्रवत्याः श्रीलक्ष्मी नामधेवत्याः यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानस्य भारद्वाज गोत्रोद्भवस्य लक्ष्मी श्रीनिवास शर्मा नामधेयस्य धर्मपत्न्याः पद्मजा नामधेवत्याः यजमानस्य ज्येष्ठकुमारस्य चरन्ते सुब्रह्मण्य भास्कर कुमार चन्द्रः शर्मा नामधेयस्य कनिष्ठकुमारस्य श्रीवेंकट श्रीहांसपूर्वकं कुमार शर्मा नामधेयस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य पुलिगोल गोत्रोद्भवस्य रमणारेड्डी नामधेयस्य चित्ता नक्षत्रे तुलारासो जातस्य दीप्ति नामधेवत्याः पूर्वाभाद्रा नक्षत्रे मेघरासो जातवत्याः यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य नागुलगोत्रोद्भवस्य बृन्दा नामधेवत्याः उत्तराभाद्रा नक्षत्रे मेघरासो जातवत्याः चन्द्रकुमारी नामधेवत्याः यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य नागुलगोत्रोद्भवस्य स्रवन्ती नामधेवत्याः श्रवणा नक्षत्रे मकररासो जातवत्याः यजमानस्य कुटुम्बानाम् आयुष्याभिवृद्ध्यर्थं अस्य यजमानस्य श्रीवत्सगोत्रोद्भवस्य सतीश कुमार नामधेयस्य धनिष्ठा नक्षत्रे कुम्भरासो जातस्य स्वाति नामधेवत्याः उत्तरफल्गुनी नक्षत्रे कन्यारासो जातवत्याः जयसाय सुखेत नामधेयस्य उत्तराषाढ़ नक्षत्रे जातस्य षण्मुखसाय श्रीवत्ससाकेत नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य हरिदशगोत्रोद्भवस्य वेंकटसाई श्रवण नामधेयस्य उत्तराभाद्रा नक्षत्रे मेघरासो जातस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य कौंडिन्यसगोत्रोद्भवस्य श्रीलतामूर्ति नामधेवत्याः आश्लेषा नक्षत्रे कर्काटकरासो जातस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य वाल्मीकिगोत्रोद्भवस्य तरन्नामधेयस्य स्वाति नक्षत्रे तुलारासो जातस्य गायत्री अभिनिका नामधेवत्याः अश्विनी नक्षत्रे मेषरासो जातवत्याः अभिता नामधेवत्याः हस्ता नक्षत्रे कन्यारासो जातवत्याः महिता नामधेवत्याः मखा नक्षत्रे सिंहरासो जातवत्याः यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य कौंडिन्यगोत्रोद्भवस्य आनन्दबाबु नामधेयस्य माधवी नामधेवत्याः जयचंद नामधेयस्य पुनीत नामधेयस्य भारती कस्तूरी नामधेवत्याः यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य साई अखिल आदित्य नामधेयस्य मृगशीर्षा नक्षत्रे वृषभरासो जातस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य पांडवगोत्रोद्भवस्य साई अखिल आदित्य नामधेयस्य मृगशीर्षा नक्षत्रे वृषभरासो जातस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य भारद्वाज गोत्रोद्भवस्य श्री साई लक्ष्मी कीर्ति नामधेयस्य ज्येष्ठा नक्षत्रे वृश्चिकरासो जातवत्याः यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य भारद्वाज गोत्रोद्भवस्य वाणी वेदना नामधेवत्याः पुष्यमे नक्षत्रे कर्काटकरासो जातवत्याः वेंकटेश्वर नामधेयस्य हस्ता नक्षत्रे कन्यारासो जातस्य श्रीकर नामधेयस्य पूर्वाभाद्रा नक्षत्रे मेघरासो जातस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य वेल्तिचर्लगोत्रोद्भवस्य सत्यप्रकाश नामधेयस्य पुनर्वसु नक्षत्रे कर्काटकरासो जातस्य पद्मसौजन्या नामधेवत्याः पूर्वफल्गुनी नक्षत्रे सिंहरासो जातवत्याः
तन्वी नामधेयवत्याः स्वाति नक्षत्रे तुलारासो जातवत्याः प्रिया नामधेयस्याः पूर्वाषाढा नक्षत्रे धनुरासो जातवत्याः यजमानसह कुटुम्बानामायुष्यावृद्ध्यर्थम् अस्य यजमानस्य येन्नोलगोत्रोद्भवस्य संविरेड्डी नामधेयस्याः सुहासिनी नामधेयवत्याः रेवती नक्षत्रे मेघरासो जातवत्याः श्रीरश्मी नामधेयवत्याः धनिष्ठा नक्षत्रे कुम्भरासो जातवत्याः सार्वाणी नामधेयवत्याः रेवती नक्षत्रे मेघरासो जातवत्याः यजमानसह कुटुम्बानामायुष्यावृद्ध्यर्थम् अस्य यजमानस्य पमिडिपालगोत्रोद्भवस्य श्रीरामाराव नामधेयस्य पुष्यभे नक्षत्रे कर्काटकरासो जातस्य उमालक्ष्मी वेङ्कटरत्ननुकेश्वरी पापायम्मा नामधेयवत्याः कृत्तिका नक्षत्रे जातवत्याः यजमानसह कुटुम्बानामायुष्यावृद्ध्यर्थम् अस्य यजमानस्य शिवगोत्रोद्भवस्य वेङ्कटरत्नं नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य सुजातारत्नं नामधेयवत्याः धनिष्ठा नक्षत्रे मकररासो जातस्य यजमानसह कुटुम्बानामायुष्यावृद्ध्यर्थम् अस्य यजमानस्य पालिङ्गलगोत्रोद्भवस्य श्रीनिवास चैतन्य नामधेयस्य मकर नक्षत्रे सिंहरासो जातस्य रूपा नामधेयवत्याः स्वाति नक्षत्रे तुलारासो जातवत्याः यजमानसह कुटुम्बानामायुष्यावृद्ध्यर्थम् अस्य यजमानस्य भंसल गोत्रोद्भवस्य अवधेश भंसल नामधेयस्य अश्विनी नक्षत्रे मेषरासो जातस्य धृतिका इनुमत्ती नामधेयवत्याः उत्तरफल्गुनी नक्षत्रे जातवत्याः यजमानसह कुटुम्बानामायुष्यावृद्ध्यर्थम् अस्य यजमानस्य भंसल गोत्रोद्भवस्य अजितेश भंसल नामधेयस्य अश्विनी नक्षत्रे मेषरासो जातस्य यजमानसह कुटुम्बानामायुष्यावृद्ध्यर्थम् अस्य यजमानस्य भंसल गोत्रोद्भवस्य सुखपाल भंसल नामधेयस्य उषा भंसल नामधेयवत्याः यजमानसह कुटुम्बानामायुष्यावृद्ध्यर्थम् अस्य यजमानस्य अक्षत्रे गोत्रोद्भवस्य सुरेश नामधेयस्य रेवती नक्षत्रे मेघरासो जातस्य यजमानसह कुटुम्बानामायुष्यावृद्ध्यर्थम् अस्य यजमानस्य सुस्यालगोत्रोद्भवस्य अनन्तवेङ्कटलिखिता नामधेयवत्याः भरणी नक्षत्रे मेषरासो जातस्य मणिकण्ठा नामधेयस्य भरणी नक्षत्रे मेषरासो जातस्य यजमानसह कुटुम्बानामायुष्यावृद्ध्यर्थम् अस्य यजमानस्य पशुपलेट गोत्रोद्भवस्य अभिलाष नामधेयस्य रेवती नक्षत्रे मेषरासो जातस्य शीतलकिरण नामधेयवत्याः अश्विनी नक्षत्रे मेषरासो जातवत्याः श्री आराध्या नामधेयवत्याः यजमानसह कुटुम्बानामायुष्यावृद्ध्यर्थम् अस्य यजमानस्य पच्चपालगोत्रोद्भवस्य सुधीर नामधेयस्य शशिकला नामधेयवत्याः साईस्तेज नामधेयस्य यजमानसह कुटुम्बानामायुष्यावृद्ध्यर्थम् अस्य यजमानस्य चिरुकुनोलगोत्रोद्भवस्य अशोक कुमार नामधेयस्य राधिका नामधेयवत्याः वंशीकृष्णा नामधेयस्य यजमानसह कुटुम्बानामायुष्यावृद्ध्यर्थम् अस्य यजमानस्य कश्यपसगोत्रोद्भवस्य लावण्या सुप्रिया नामधेयवत्याः यजमानसह कुटुम्बानामायुष्यावृद्ध्यर्थम् अस्य यजमानस्य देवभद्रब्रह्मस्य गोत्रोद्भवस्य रमेश कुमार नामधेयस्य आश्लेषा नक्षत्रे कर्काटकरासो जातस्य कुमार्याः सूर्यसाई पूजिता नामधेयवत्याः हस्ता नक्षत्रे कन्यारासो जातवत्याः यजमानसह कुटुम्बानामायुष्यावृद्ध्यर्थम् अस्य यजमानस्य परिस्यङ्गब्रह्मस्य गोत्रोद्भवस्य जगन्नाथराव नामधेयस्य अश्विनी नक्षत्रे मेषरासो जातस्य वेङ्कटलक्ष्मी नामधेयवत्याः पूर्वाषाढा नक्षत्रे धनुरासो जातवत्याः मोहिनी अन्नपूर्ण पद्मावती नामधेयवत्याः पूर्वफल्गुनी नक्षत्रे सिंहरासो जातस्य यजमानसह कुटुम्बानामायुष्यावृद्ध्यर्थम् अस्य यजमानस्य गार्गसगोत्रोद्भवस्य भरतजानी नामधेयस्य गंगा भवानी जानी नामधेयवत्याः हेमा जानी नामधेयवत्याः जयजानी नामधेयस्य यजमानसह कुटुम्बानामायुष्यावृद्ध्यर्थम् अस्य यजमानस्य करिमलगोत्रोद्भवस्य वेङ्कटरमणा नामधेयस्य वीणा नामधेयवत्याः प्रदीप नामधेयस्य सुष्मिता नामधेयवत्याः राकेश नामधेयस्य यजमानसह कुटुम्बानामायुष्यावृद्ध्यर्थम् अस्य यजमानस्य नल्लवेणुगोत्रोद्भवस्य सुभाष चंद्र नामधेयस्य ज्येष्ठा नक्षत्रे वृश्चिकरासो जातस्य स्पन्दना नामधेयवती उत्तराभाद्रा नक्षत्रे मीनरासो जातस्य यजमानसह कुटुम्बानामायुष्यावृद्ध्यर्थम् अस्य यजमानस्य नागुलगोत्रोद्भवस्य ममता नामधेयवत्याः यजमानसह कुटुम्बानामायुष्यावृद्ध्यर्थम्